तृतीयम् एककं शास्त्रीयता। आमुखम् राष्ट्रे वर्तमानानां समस्यानां परिहाराय विज्ञानस्य भूमिका महती अस्ति। स्वातन्त्र्यानन्तरं भारतस्य बहिराकाशक्षेत्रे अनेकानि गवेषणानि सञ्जातानि। छात्रेषु युक्तिचिन्तनं, शास्त्राभिमुख्यम्, अन्वेषणोत्सुकताम्, आत्मविश्वासञ्च वर्धयितुं कथाः, लेखनानि, यात्राविवरणानि इत्यादीनि साहित्यरूपाण्यपि आवश्यकानि। एककेऽस्मिन् तादृशमेकं यात्राविवरणं कथा च अन्तर्भवति। सप्तमः पाठः अनन्तं विश्वमज्ञातम्। पूर्णशुभ्रवर्णक्षेपण्यां भारतं त्रिवर्णध्वजः गणना 3 2 1 0। यदा उक्तं तदा मातुराह्वानं श्रुत्वा झटिति स्वापात् उत्थिता आर्या। सा अद्य तुम्पा विक्रम साराभाई विक्षेपणकेन्द्रं प्रति अध्ययनयात्रायै सोत्साहं सज्जा अभवत्। प्रभाते 6 वादने एव तुम्बां प्राप। आरब समुद्रतटे वृक्षैः आवृतम् ऊर्ध्वं विराजमानं तुम्बा विक्रम साराभाई विक्षेपणकेन्द्रम्। अत्युन्नतैः तरङ्गैः शोभायमानः समुद्रः। प्रवेशनकवाटे वर्तमाना क्षेपण्याः प्रतिकृतिः। पार्श्वे रेल् मार्गः। तत्रैव क्रैस्तवदेवालये स्थितः सङ्ग्रहालयः। बहिराकाशशास्त्ररङ्गे अस्माभिः इतः पर्यन्तम् आर्जितायाः प्रोन्नतेः स्मारकाणि, चित्राणि, क्षेपणीनाम् आदर्शानि च तत्र प्रदर्शितानि। चान्द्रयान्, गगनयान्, मङ्गलयान्, आदित्या, पृथ्वी, अग्नि, ब्रह्मोस् इत्यादीनि संस्कृतनामानि तत्र तत्र दृष्ट्वा अभिमानेन विस्मिता जाता। 63-900तमे वर्षे तुम्बेति तीरदेशग्रामे भारतस्य प्रथमं विक्षेपणकेन्द्रं प्रारभत। ISRO संस्थायाः प्रथम अध्यक्षस्य विक्रम साराभाई महोदयस्य, भारतस्य पूर्वराष्ट्रपतेः APJ अब्दुल् कलाम महाभागस्य, इतरेषां शास्त्रज्ञानां च योगदानमधिकृत्य मार्गदर्शकः विवृणोति। विविधैः विक्षेपणैः कृषि, परिस्थिति, अन्तर्जालेत्यादिषु जाता प्रगतिः अद्भुतावहा एव। ततः प्रतिमासं तृतीये बुधवासरे विक्षिप्यमाणां ध्वनिक्षेपणीं द्रष्टुं वयं गताः। तत्र क्षेपणं द्रष्टुं पूर्वमेव बहवो जनाः उपस्थिताः आसन्। यदा ध्वनिक्षेपणी विहायसम् उन्नीता तदा मे मनोऽपि तेन उड्डीनम्।